कनकधारास्तत्रम् वन्दे बन्दारु मन्दारमिन्दिरानन्दकन्दलम् अमङ्दानन्दशन्दोः बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुटाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि माला दृशर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सम्भवायाः आमीलिताख्यमधिगम्य मुदा मुकुन्दम् आनन्दकं दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनिकपक्वनेत्रं भूते भवेन्म भुजङ्गसायङ्गनायाः बाह्वन्तरे मधुजितः श्रितकौस्तुभेया हरावळिव हरिनीलमयी विभाति कामप्रदा भगवतपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाङ्बुदाळी ललितोरसिकैटभारेः धराधरे स्फुरति या तटिदङ्गनेव मातुश्मस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यप्तभावात् माङ्गल्यभाजी मधुमाथिनि मन्मथेन मया पतेत्तदिह मन्थरमिक्षणार्धं मन्दालसं च मकरालयकन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदख्यम् आनन्दहेतुरधिकं मुरविद्विषपि ईशन्निषीदतु मयि क्षणमिक्षणार्थम् इन्दिवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टं पुष्टिं कृपीष्ट मम पुष्करविष्टरायाः दध्यायानुपवनद्रविणम्बुधारा मस्मिन् किञ्चन विहङ्गशिशो विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनम्बुवाः गिरिदेवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकिलीषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमस्तु शुभकर्मफलप्रसूत्यै रत्यै नमस्तु रमणीयगुणार्णवायै शक्त्यै नमस्तु शतपत्रनिकेतनायै पुष्ट्यै नमस्तु पुरुषोत्तमवल्लभायै नमस्तेस्तु नाळिकनिभाननायै नमस्तु दुग्धदधिजन्मभूम्यै नमस्तु समामृतसोदरायै नमस्तु नारायणवल्लभायै नमस्तु हेमाम्बुजपीठिकायै नमस्तु भूमण्डलनायिकायै नमस्तु देवादिदयापरायै नमस्तु शारङ्गायुधवल्लभायै नमस्तु देवै भृगुनन्दनायै नमस्तु विष्णुरुरसिस्थितायै नमस्तु लक्ष्म्यै कमलालयायै नमस्तु दामोदरवल्लभायै नमस्तु कान्त्यै कमलेक्षणायै नमस्तु भूत्यै भुवनप्रसूत्यै नमस्तु देवादिभिरर्चितायै नमस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि शररुहाक्षि त्वदङ्गनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशङ्कलयन्तु नान्ये यक्ताटख्यसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये
सरोजहस्ते धवळतमाशुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनककुङ्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाख्य वल्लभे त्वं करुणापुरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानं प्रथमं पत्रमकृत्रिमं दयायाः स्तवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि बुद्धभाविताशयाः सुवर्णधारास्तोत्रं यच्छङ्करार्चाय निर्मितं त्रिसन्ध्यं यः पठेत् नित्यं स कुबेरसमो भवेत् इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतो कनकधारास्तोत्रं सम्पूर्णम्। ॐ श्रीमहालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ श्रीमहालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ